Yeah. Hari Om, Shri Gurubhyo Namaha. Let's start with prayer. Narayanam Suragurum Jagadekanaatham Bhakta Priyam Sakalaloka Namaskritam Cha Traiguണ്यवर्जितमजं विभुमाद्यमीशं वन्दे भवघ्नम् अमरासुरसिद्धवन्द्यम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्. Okay. Yeah. Today's shlokas verses 31 to 40. सर्वभूतस्थितं यो मां सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि सर्वथा वर्तमानोऽपि स योगी मयि वर्तते. स योगी मयि वर्तते. सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते. सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते. आत्मौपम्येन सर्वत्र आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं सुखं वा यदि वा दुःखं स योगी परमो मतः. स योगी परमो मतः. आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः. आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः. अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन साम्येन मधुसूदन एतस्याहं न पश्यामि एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्. चञ्चलत्वात् स्थितिं स्थिराम्. अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः
साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। चञ्चलं हि मनः कृष्ण चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् वायोरिव सुदुष्करम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच असंशयं महाबाहो श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय अभ्यासेन तु कौन्तेय वैराग्येण च गुह्यते। वैराग्येण च गृह्यते। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। असंयतात्मना योगः असंयतात्मना योगः दुष्प्राप इति मे मतिः। दुष्प्राप इति मे मतिः। वश्यात्मना तु यतता वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः। शक्यो वाप्तुमुपायतः। असंयतात्मना योगः दुष्प्राप इति मे मतिः। वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः। असंयतात्मना योगः दुष्प्राप इति मे मतिः।
वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः। अर्जुन उवाच अयति श्रद्धयोपेतः अर्जुन उवाच अयति श्रद्धयोपेतः योगाच्चलितमानसः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिम् अप्राप्य योगसंसिद्धिम् कां गतिं कृष्ण गच्छति। तां गतिं कृष्ण गच्छति। अर्जुन उवाच अयति श्रद्धयोपेतः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति। अर्जुन उवाच अयति श्रद्धयोपेतः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति। कच्चिन्नो भयविभ्रष्टः कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति। छिन्नाभ्रमिव नश्यति। अप्रतिष्ठो महाबाहो अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। विमूढो ब्रह्मणः पथि। कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति। अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति। अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। एतन्मे संशयं कृष्ण एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः। चेतुमर्हस्य शेषतः। त्वदन्यः संशयस्यास्य त्वदन्यः संशयस्यास्य छेत्ता न ह्युपपद्यते। चेत्ता न ह्युपपद्यते। एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः। त्वदन्यः संशयस्यास्य छेत्ता न ह्युपपद्यते। एतन्मे संशयं कृष्ण छेतुमर्हस्य शेषतः। त्वदन्यसंशयस्यास्य छेत्ता न ह्युपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते।
विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। दुर्गतिं तात गच्छति। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। Thank you, Neetaji. Any doubts in these shlokas? No, they are straightforward, aren't they? Yeah, okay. So, Devalji, yeah, let's go with the last session's practice. Yeah, these are a bit harder. Yeah. सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगवियोगं योगस्य चितम् न निश्चयेन योक्तव्यः योगो निर्वेण चेतसा संकल्पप्रभावान् कामान् त्यक्त्वा सर्वान् शेषतः मनस्सैवेन्द्रियग्रामम् विनियम्य समन्ततः शनैः-शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न कञ्चदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलं स्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूमकल्मषम् युञ्जनैवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखं श्रुते सर्वभूतस्थ आत्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः
यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति. Thank you, Devalji. Only in this 28 shloka number, fourth pada, it's Atyantam Sukhamashnute, not Shra. अत्यंत सुखमश्नुते. No, अश्नुते. Mashnute. It's not Shra, it is Shnu. Shnu. Mashnute. Mashnute. Perfect. Okay. It is showing Shra, na? So I was pronouncing. No, it's Sh and there is a N. No. Yeah. Ashnute. Okay. So any doubts? Okay. So let's I had actually one. So if you go back to that long paragraph, okay. this one, the 23rd one. Yeah. In some other book I saw, it says Dukkha Sanyoga, Viyoga Yoga Sanya. So it is breaking there. Yeah, it's like Tam Vidya Dukkha Sanyoga Viyogam Yoga Sannitam. Yeah, so but there is a little break between that G and the V. But we are not doing it. Between G and? This, so Dukkha Sanyoga, Viyogam Yoga Sanya. Yeah, that way. Like between the G and the V. Okay. Actually, we say the whole two padas together as a Okay, yeah. Okay, let's practice today's shlokas. So, Devalji, start with the first one and then let's continue. Okay. Sarvabhutasthitham yo mam bhujatyekatvamasthitah sarvatha vartamanopi sayogi mahi vartate. It's Atma. Sorry. okay. It's bhajateka tvamastitah. Bhajatyeka त्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते. Shall I go the next one? आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः. Okay. So, anybody? Yeah. Arjuna Vacha Yoyam Yogastvaya Proktaha Samyena Madhusudana Etasyaham na pashyami Chanchalatva Sthitin Sthiram. Chanchalam hi manah Krishna pramadi balavadrudam tasyaham nigraham manye vayoriva dushkaram. Shri Bhagavanuvacha asamshayam mahabaho mano Durnigraham chalam abhyasena tu kaunteya vairagyena cha gृह्यते. असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्येत्मना तु सततं शक्यो वाप्तुमशेषतः. Vashyatmana tu yatata
शक्यो वाप्तुमुपायतः। अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्छलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति। कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण छेतुम् अर्हस्य शेषतः त्वदन्यः संशयस्यास्य छेत्ता न ह्युपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। Fifth question. Okay. So if there are no doubts, then let's close this session. And Thank you very much. Neetaji, Thank you. any announcement? No, nothing. Okay. Thank you very much. Thank you. Thank you, Krishna Arpanam.